राकोलूकस्य शास्त्रचिकित्सा। छलवान् त्रिविक्रमः स्वपरिश्रमम् अपरित्यज्यन् पुनरपि वृक्षसमीपं गत्वा वृक्षात् शवम् अवतार्य स्कन्धे आरोप्य यथा पूर्वं मौनेन श्मशानाभिमुखं प्रस्थितवान्। तदा शवान्तर्गतः वेतालः उक्तवान्, हे राजन्, भयजनके अस्मिन् श्मशाने मध्यरात्रे भवान् कस्य साहाय्यार्थम् एतावत् कष्टम् अनुभवन् अस्ति इति न जाने अहम्। भवतः साहाय्यापेक्षी कश्चित् मेधावी पण्डितः वा स्यात् चेत् भवता बहु जागरूकतया भवितव्यम्। यतः स्वार्थिनः सामान्यजनाः यावत् अपायकराः ततोपि अधिकम् अपायकारिणः भवन्ति स्वार्थिनः पण्डिताः मेधाविनः च। आजन्म मूढः कश्चित् कस्यचित् वेतालस्य अनुग्रहेण मेधावी सन् अन्ते तस्मै वेतालाय एव दुह्यति। तस्य कृतघ्नस्य कथाम् अधुना वदामि। मार्गायासोपशमनार्थं तां कथां श्रद्धया शृणोतु तावत् इति। ततः सः कथायाः आरम्भं कृतवान्। वैशालीदेशे केशवः नाम कश्चित् युवकः आसीत्। बाल्ये एव तस्य मातापितरौ दिवङ्गतौ आस्ताम्। ततः तस्य मातुलः एव तं पोषितवान् आसीत्। केशवः जन्मना एव मन्दबुद्धिः आसीत्। विद्या तस्य बुद्धिं न प्रविष्टवती एव। सर्वे तं मूर्ख इत्येव आह्वयन्ति स्म। तस्य सहपाठिनः सर्वे अध्ययनं समाप्य उत्तमं सर्वकारीयम् उद्योगम् अपि प्राप्तवन्तः आसन्। परं केशवः यथा पूर्वं मन्दः एव आसीत्। तस्य मातुलः महाधनिकः आसीत्। तस्य पुत्री अत्यन्तं कुरूपा आसीत्। मन्दबुद्धये केशवाय एव पुत्रीं दत्त्वा विवाहं कृतवान् तस्य मातुलः। अल्पे एव काले सः मातुलः दिवङ्गतः अपि। राजसभायां कार्यं करणीयम् इति बहुदिनानाम् इच्छा आसीत् केशवस्य। तदर्थं योग्यतां सम्पादयितुम् अहर्निशं पठति स्म सः। किन्तु किमपि अवगन्तुं तु न शक्नोति स्म। यद्यपि सर्वे तस्य मित्राणि तम् उपहसन्ति स्म, तथापि तस्मिन् महती प्रीतिः आसीत् तेषाम्। यतः सः भयं नाम किम् इत्येव न जानाति स्म। मित्रैः उक्तानि साहसमयानि कष्टकराणि अपि कार्याणि सः निर्भयेन करोति स्म। तस्मात् नगरात् अनतिदूरे एकं पुरातनं दुर्गम् आसीत्। तत्र एकं श्मशानमपि आसीत्। श्मशाने पिशाचाः सञ्चरन्ति इति किंवदन्ती सर्वत्र प्रसृता आसीत्। दुर्गां प्रविष्टवन्तः केऽपि न प्रत्यागताः इति कारणेन अधुना तत्र केऽपि न गच्छन्ति स्म। केशवस्य केचन सुहृदः कदाचित् केशवम् उद्दिश्य, भवता एकाकिना रात्रिसमये दुर्गं प्रति गन्तव्यम्, तत्र गतम् इत्यस्य प्रमाणीकरणार्थं ततः भवता किञ्चित् वस्तु आनेतव्यम्। एतत् कर्तुं भवान् शक्नोति किम् इति पृष्टवन्तः। अस्तु इति अङ्गीकृत्य केशवः धैर्येण एकाकी श्मशानं गतवान्। रात्रौ विचित्रान् शब्दान् शृण्वन् एव दुर्गस्य अन्तः परिभ्रमणं कृतवान् सः। तदा तस्य पादे किञ्चित् कपालं लग्नम्। अभिज्ञानार्थं तदेव स्वीकृत्य ततः सः प्रत्यागतवान्। तत् मित्रेभ्यः दर्शितवान् च। कपालं दृष्ट्वा भीताः तस्य सुहृदः कपालं कुत्रापि नद्यां क्षिपतु
इति तं बोधितवन्तः। तथापि केशवः तेषाम् उपदेशम् अशृण्वन् कपालम् आनीय स्वगृहस्य अट्टे क्षिप्तवान्। तस्यां रात्रौ केशवः गाढनिद्रायां निलीनः आसीत्। तदा केनचित् शब्देन सः जागरितः सन् उत्थाय दृष्टवान्। सः यत्र कपालं स्थापितवान् आसीत् तत्र कश्चन भयङ्करः आकारः स्थितः आसीत्। तस्य शरीरं ताम्रवर्णोपेतं, शिरः श्मश्रुः, नेत्रस्य कनीनिका च श्वेतानि आसन्। नेत्रद्वयमपि अग्निगोलकम् इव आसीत्। केशवः निर्निमेषं तम् आकारमेव दृष्टवान्। तदा सः आकारः, भवतः धैर्यं साहसं च प्रशंसनीयम्। अतिथिरूपेण मां स्वगृहे भवान् स्थापितवान् अस्ति। अतः यदा भवान् स्मरति तदा अहं प्रत्यक्षः भविष्यामि। तदा आवां विविधविषयान् अधिकृत्य सम्भाषणं करवाव। यदा भवान् मत्तः भयम् अनुभवति तदा एतत् कपालं स्वस्थाने एव नीत्वा क्षिपतु। ततः परम् अहं पुनः भवतः दृष्टिगोचरः न भविष्यामि इति। केशवः हसन्, भयं नाम किम् इत्येव अहं न जानामि। भवतु, भवान् कः? प्रथमं वदतु इति उक्तवान्। अहं राकोलूकः। अहं बहुविद्याः जानामि। मम प्रियविषयः शस्त्रचिकित्सा इति उक्तवान् सः आकारः। केशवः किमपि वक्तुम् उद्युक्तः, परं सूर्योदयस्य सूचनारूपेण कुक्कुटरवः श्रुतः इति कारणेन राकोलूकः अदृश्यः अभवत्। अनन्तरदिने मध्यरात्रे केशवेन यदा स्मृतं तदा राकोलूकः प्रत्यक्षः अभवत्। द्वौ अपि मिलित्वा समीपे विद्यमानं शिथिलं देवीमन्दिरं गत्वा बहुकालं जल्पनं कृतवन्तौ। एवं तदारभ्य केशवः तदा तदा मध्यरात्रे राकोलूकेन सह गत्वा वार्तालापं करोति स्म। कानिचन दिनानि अतीतानि। प्रतिदिनं पतिः मध्यरात्रे कुत्रापि गत्वा आगच्छति इति ज्ञातवती तस्य पत्नी संशयेन, किमर्थं भवान् गच्छति इति पृष्टवती। केशवः सत्यमेव उक्तवान्। पिशाचेन सह स्नेहः मास्तु। अग्रे सः किमपि कुर्यात्, कथमपि तस्मात् मुक्तः भवतु इति तस्य पत्नी प्रार्थितवती। पिशाचः दुष्टः चेत् एतावति काले एव किमपि अकरिष्यत्। अपि च वयं तम् इदानीं प्रेषयेम चेत् तेनैव कोपेन कदाचित् अपकुर्यात् सः। अतः एवमेव भवाम इति उक्तवान् केशवः। केषुचित् एव दिनेषु राकोलूकः ज्ञातवान् यत् केशवः मूर्खः इति। सः केशवस्य पाठनम् आरब्धवान्। परं केशवस्य ग्रहणशक्तिः दुर्बला आसीत्। अतः शीघ्रं विषयग्रहणं न भवति स्म। तद्दृष्ट्वा राकोलूकस्य कोपः आगच्छति स्म। कदाचित् चतुरङ्गक्रीडासमये केशवः शीघ्रमेव पराजितः अभवत्। कोपेन राकोलूकः अदृश्यः अभवत्। स्वस्य मूर्खतां निन्दन् केशवः गृहम् आगत्य शयनं कृतवान्। निद्रायां सः महत्या वेदनया जागरितः अभवत्। नेत्रे उन्मील्य दृष्टवान् सः। हस्ते तीक्ष्णां छुरिकां गृहीतवान् राकोलूकः तेन दृष्टः। विद्यमाने मन्दप्रकाशे छुरिकायां रक्तबिन्दवः अपि तेन दृष्टाः। भयेन केशवः मूर्छितः अभवत्। किञ्चित् कालानन्तरं जागरणं प्राप्य नेत्रे उद्घाटितवन्तं केशवं राकोलूकः मृदु हसन्, भोः केशव, भयं मास्तु। अहं मत्समानं बुद्धिमन्तम् इच्छामि।
अतः इदानीं भवन्तं बुद्धिमन्तं कृतवान् अस्मि। इतः परं भवता सह समययापने मम क्लेशः न भविष्यति इति। केषुचित् एव दिनेषु केशवस्य सर्वाः विद्याः हृद्गताः अभवन्। तस्य असामान्यां बुद्धिमत्तां दृष्ट्वा सर्वे आश्चर्यचकिताः। राजास्थाने सः उत्तमम् उद्योगम् अपि प्राप्तवान्। पतौ परिवर्तनं यत् दृश्यते तस्य कारणं पिशाचः एव इति केशवस्य पत्नी जानाति स्म। कदाचित् चिन्तामग्नं केशवं दृष्ट्वा राकोलूकः तं कारणं पृष्टवान्। मम यदा बुद्धिः नासीत् तदा एव मम विवाहः अभवत्। मम पत्नी कुरूपा चेदपि तस्यां मम प्रीतिः अस्ति। तस्याः सुन्दरस्य अङ्गसौष्ठवस्य अनुगुणं रूपम् अपि यदि अभविष्यत् तर्हि मम सन्तोषः अभविष्यत् इति दुःखेन उक्तवान् केशवः। अहं भवतः पत्नीं सुन्दरीं करिष्यामि, किन्तु तदर्थं भवता प्रतीक्षा करणीया। वयसः, शरीरवर्णस्य, औन्नत्यस्य च अनुगुणम् अनुरूपं मुखं मया अन्वेष्टव्यम् इति उक्तवान् राकोलूकः। राकोलूकेन उक्तं सम्यक् न ज्ञातं चेदपि स्वस्य अङ्गीकारं दत्तवान् केशवः। मासात् अनन्तरं कदाचित् राकोलूकः केशवं निद्रातः उत्थाप्य एकवारं भवतः पत्नीं पश्यतु इति उक्तवान् उत्साहेन। केशवः झटिति प्रकोष्ठं गत्वा पत्नीं दृष्ट्वा नितराम् आश्चर्यचकितः अभवत्। अप्सराः इव अपूर्वसुन्दरी जाता आसीत् तस्य पत्नी। अनन्तरदिने स्वप्रकोष्ठे दर्पणे स्वकीयं मुखं दृष्ट्वा सम्भ्रमेण उच्चैः क्रन्दनं कृतवती केशवस्य पत्नी। राकोलूकः एतादृशं रूपं भवत्यै दत्तवान् अस्ति इति पत्नीम् उक्तवान् केशवः। तादृशरूपप्राप्त्या केशवस्य पत्नी सन्तुष्टा न अभवत्। पिशाचस्य स्नेहेन भाविनीकाले कापि विपत्तिः सम्भवेत् इति महती भीतिः आसीत् तस्याः। एवं सति कदाचित् केशवः ज्ञातवान् यत् स्वस्य पत्न्याः यत् शिरः अधुना अस्ति तत् प्रतिवेशिराज्यस्य कस्याञ्चित् महिलायाः इति। तां कोऽपि मारयित्वा रुण्डरहितां कृतवान् आसीत्। तस्याः पतिः पत्न्याः वधकम् अन्विष्यन् यदा कदापि मम नगरम् अपि आगच्छेत् इति भीतिः प्राप्ता केशवेन। तस्यां रात्रौ केशवः प्रवृत्तं सर्वं वदतु इति राकोलूकम् अनुरोधपूर्वकम् उक्तवान्। देवानामपि वरं दातुं मम सामर्थ्यं नास्ति। अहं काश्चन रहस्यविद्याः शस्त्रचिकित्सां च जानामि। तेनैव अहम् अन्यस्य कस्यचित् मेधाविनः मस्तिष्कं भवतः शिरसः अन्तः योजितवान्, भवन्तं बुद्धिमन्तं कृतवान् च। तथैव भवतः पत्न्याः शरीरे अपि कस्याश्चित् सुन्दर्याः शिरः योजितवान् अस्मि इति उक्तवान् राकोलूकः। अहो, कीदृशम् अकार्यं कृतवान् भवान्! भवान् एव तां सुन्दरीं मारितवान् इति इदानीं ज्ञातं मया इति उक्तवान् केशवः। तच्छ्रुतवतः राकोलूकस्य नेत्रे कोपेन रक्ते जाते। सः उच्चस्वरेण, भोः केशव, गतजन्मनः पापानां कारणेन एव अहम् एतत् जन्म प्राप्तवान् अस्मि। तथा सति कथं पापकार्यं कर्तुं मम मनः भवेत्? पूर्वमेव केनचित् तस्याः सुन्दर्याः शिरः कर्तितम् आसीत्। अहं तत् उपयुक्तवान् तावदेव इति उक्तवान्। तादृशं घोरं कृत्यं पश्यन् अपि किमर्थं भवान् तं तस्मात् न निवारितवान्? इति पृष्टवान् केशवः कोपेन। पूर्वमेव अहम् उक्तवान् अस्मि यत् देवानाम् इव मम शक्तिः नास्ति इति।
भूतं भविष्यं च ज्ञातुम् अहं न शक्नोमि। पापकार्येभ्यः मनुष्याणां निवारणं मम कार्यं न इति आत्मनः कृतं समर्थितवान् राकोलूकः। भवतु नाम अधुना तस्याः सुन्दर्याः पतिः वधकम् अन्विष्य अत्रापि आगच्छेत्। मम पत्नीं दृष्ट्वा सः राज्ञे निवेदयति चेत् अग्रे मम का गतिः इति वदन् चिन्तया शिरसः उपरि हस्तौ स्थापयित्वा उपविष्टवान् केशवः। चिन्ता मास्तु, तं भवान् अत्र आनयतु, अहं प्रवृत्तं सर्वं तं वदिष्यामि इति उक्तवान् राकोलूकः। भवान् तं वक्तुं सिद्धः स्यात्, किन्तु सः भवतः पुरतः धैर्येण तिष्ठेत् खलु। भवतः वचने सः किं विश्वासं कुर्यात्? अन्यच्च भवान् राजसभाम् आगत्य सत्यं वक्तुं किं शक्नोति? भवता उक्ते अपि पिशाचस्य भवतः वचने को वा विश्वसिति? मम मरणदण्डः निश्चितः एव इति वदन् केशवः रोदनम् आरब्धवान्। तच्छ्रुत्वा राकोलूकः उक्तवान्, भोः, भवतः भयं मास्तु। यदि तथा स्यात् तर्हि मम शस्त्रचिकित्साज्ञानेन अहं भवन्तं जीविष्यामि। यस्मिन् दिने सः राज्ञः पुरतः दोषारोपणं करिष्यति तद्दिने रात्रौ एव अहं भवतोः शिरः शस्त्रचिकित्सया परिवर्तयिष्यामि। राजभटाः तम् अपराधिनं मत्वा तस्य एव बन्धनं करिष्यन्ति, दण्डयिष्यन्ति च। भवतः कोऽपि अपायः न भविष्यति। कथम् अस्ति राकोलूकस्य मम उपायः इति। सर्वं श्रुत्वा महान्तं खेदं प्राप्य अपि आत्मानं संयम्य केशवः मौनेन स्थितवान्। यथा पूर्वं तेन सह उत्साहेन एव क्रीडितवान् सः। अनन्तरदिने सूर्योदयसमये केशवः तत्कपालं नीत्वा दूरे विद्यमाने श्मशाने भूमौ निखातवान्। पश्चात् तस्मात् एव रात्रौ पत्न्या सह तत् नगरं परित्यज्य दूरे विद्यमानं किञ्चित् नगरं गतवान् च। एवं कथां समाप्य वेतालः, हे राजन्, इदानीं भवान् वदतु यत् केशवेन कृतं युक्तम् उत अयुक्तमिति। राकोलूकः द्विवारं तस्य साहाय्यं कृतवान्। तृतीयवारमपि सः यदि स्वकथनानुसारं साहाय्यम् अकरिष्यत् तर्हि केशवेन नगरं त्यक्तव्यं न अभविष्यत्। अपि च राकोलूकेन सह स्नेहः मास्तु इति केशवस्य पत्नी पूर्वमेव बहुधा उक्तवती आसीत्। तथापि तदा तस्याः वचनम् अश्रुत्वा राकोलूकस्य मैत्रीं सम्पादितवान् केशवः अन्ते पत्न्याः प्रेरणया विना एव राकोलूकं दूरीकृतवान्। इतः परं मम राकोलूकस्य साहाय्यस्य आवश्यकता नास्ति इति केशवः चिन्तितवान् वा? केशवस्य एतादृशं प्रवर्तनं कृतघ्नतायुक्तम् इति भवान् न चिन्तयति किम्? मम एतेषां प्रश्नानाम् उत्तरं जानन् अपि भवान् मौनं तिष्ठेत् चेत् भवतः शिरः सहस्रधा छिन्नं भविष्यति इति उक्तवान्। तदा मौनं स्थातुम् अशक्तः त्रिविक्रमः उक्तवान्, केशवस्य तादृशपरिवर्तनस्य कारणम् अस्ति एव। राकोलूकः निस्वार्थभावनया केशवस्य साहाय्यं न कृतवान्। आत्मना सह जल्पितुं क्रीडितुं च सबलम् इच्छन् सः केशवस्य मस्तिष्कं परिवर्तितवान्, केशवस्य प्रार्थनया विना अपि। अन्यच्च मयि राकोलूकः अन्यस्य मस्तिष्कं योजितवान् इति विषयम् अज्ञात्वा एव केशवः राकोलूकं पत्न्याः सौन्दर्यं याचितवान्। अनन्तरम् एव सः वस्तुस्थितिं ज्ञातवान्। राकोलूकेन सूचितं समस्यायाः परिहारं श्रुत्वा केशवः अस्वस्थः एव अभवत्। पत्न्याः रूपपरिवर्तनेन जातं क्लेशं प्रत्यक्षं दृष्टवान् सः स्वस्य रूपपरिवर्तनं न इष्टवान्। मनुष्यस्य मुखम् एव प्रधानम्,
तस्य दर्शनेनैव व्यक्तिम् अभिजानन्ति सर्वे। सर्वोऽपि स्वयं यथा अस्ति तथैव भवितुम् इच्छति, न तु अन्यः इव। अपि च नूतनं जीवनं कथं भवेत् इति केशवस्य भयम् अपि अभवत् इति कारणेन सः कपालं नीत्वा श्मशानेन निघातवान्। अत्र कृतघ्नतायाः अंशः लेशमात्रेण अपि नास्ति इति। एवं वदता राज्ञा मौनस्य भङ्गः कृतः आसीत्। अतः वेतालः अनुक्षणम् एव अदृश्यः स ततः निर्गत्य वृक्षम् आरूढवान्।